స్టార్ట్. రేగుదత్త. నా పేరు మనస్వి. నేను ఫిఫ్త్ క్లాస్ లో చదువుతున్నాను. నా నాన్నగారు పేరు మారుతి. నా అమ్మ పేరు జగదీశ్వరి. నేను ఈరోజు ఫిఫ్త్ చాప్టర్ టెస్ట్ ఇవ్వబోతున్నాను. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. అథ పంచమోऽధ్యాయः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निश्चयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः सन्न्यासी यो न द्वेष्ट न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलं। यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति च पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तद्भवित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्रन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्निशन्निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याथाय कर्माणि सङ्गं त्यक्त्वा सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फलासक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशि। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं। तद्बुद्धयस्तदात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शिनि चैव श्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितसर्गाः येषां साम्ये स्थितं येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रहृष्येत् प्रियं प्राप्य नोद्विजेच्चाप्य नोद्विजेत्प्राप्य च प्रियम्। नोद्विजेत्प्राप्य चाप्यं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शेषु सक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगाः दुःखमाप्तुमयो गतः। योगयुक्तो मुनेर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। మనస్వి మళ్ళీ చెప్పు. రెండో పదం మిస్ అయింది చూడము. ఏ హి సంస్పర్శజ భోగాః. ये हि संस्पर्शजा भोगाः दुःखमाप्तुमयो गतः। योगयुक्तो मुनेर्ब्रह्म దుఃఖమాప్తుమయోగతః కాదు, దుఃఖయోనయ ఏవ తే. दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न ते श्रमते बुधः शक्नोति हैव यस्तोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगम् स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम्
लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैतायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यत्तेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छ विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारम् भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्व भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। మనస్వి బాగా చెప్పావమ్మా. ఒక్క చోట ఒకటే మిస్ అయింది. 22వ శ్లోక. ఏహి సంస్పర్శజా భోగాః దుఃఖయోనయ ఏవతే. నువ్వు ఎక్కడికి వెళ్ళిపోయావు? 6th శ్లోకాలోకి వెళ్ళిపోయావు. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయోగతః. బ్యాక్ వెళ్ళిపోయావు. అదొక్కటే కంప్లైంట్ తప్ప ఇంకేం లేదు. అంతేమ్మా.